शान्ति शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिः शान्तिः सर्वं शान्तिः शान्तिरेव शान्तिः मित्रस्य मा चक्षुषा सर्वाणि भूतानि समीक्षन्तां मां मित्रस्याहं चक्षुषा सर्वाणि भूतानि समीक्षे मित्रस्य चक्षुषा समीक्षामहि यत्रेत्युक्तं ममाचोक्ते सन्दृशे देव्यासं चोक्ते सन्दृशे देव्यासं नमस्ते हर्षे शोषिते नमस्ते अस्मर्चिते अन्यास्ते अस्मत्तपन्ते देह पावको अस्मत्त्वं शिवो भव नमस्ते अस्तु विद्युते नमस्ते स्तनयिन्नवे नमस्ते भगवन्नस्तो यथा समीहते यतो यथा समीहते ततो नमोऽयमुरो जन्नः प्रजाभ्यो वेदापरुभ्यः सुविद्यारः समभदीना श्यामशरदः सदं भूयश्च शरदः सतात स्वस्तिनामिन्द्रो वेदश्रवाः स्वस्तिनः पूषा विश्ववेदाः स्वस्तिनस्तादक्षो हरिहरिः स्वस्तिनो बृहस्पतिर्दधातु पयः पृथिव्यां पयो कदिषु पयो मुख्यन्तरिक्षे पयो पयस्पतिः प्रदिशः सूरसि विष्णु ध्रुवो असि वैष्णवमसि विष्णवे ओम अग्निर्देवता वायुदेवता सूर्योदेवता चन्द्रमा देवता वसुदेवता रुद्रदेवता आदित्या देवता अरुणो देवता विश्वे देवा देवता बृहस्पतिर्देवता इंद्रो देवता गरुडो देवता ओम सद्यो